श्रीदत्तात्रेयमन्त्रस जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रियं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिमि सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिमि सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिदिनि सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिदिमि सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिदिमिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिदिमिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ ओ... जटाधरं पाण्डुरङ्गं शूलस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ ओ... जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रियं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिमि सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिमि सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रियं भजे ॐ um जटाधरं yup. पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिमि सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिमि सर्वरोगहरं देवं दत्तात्रेयं महं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रियं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिमिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिमि सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रियं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानि सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानि सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ओ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रियं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानि सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानि सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलस्तं कृपानिधिं सर्वरोगहरं देवं महां भजे ॐ ओ... जटाधरं पाण्डुरङ्गं शूलस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ ओ... जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिदिमिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानि सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे ॐ जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रियमहं भजे